अम्बा, अहं गृहम् आगतवान्। श्वः आरभ्य 10 दिनपर्यन्तं मम शालायाः विरामः। बहु सम्यक्। अहं सम्यक् निद्रां करोमि। भवान् जानाति वा इदानीं किमर्थं विरामं दत्तम् इति? न अम्बा, किमर्थम् इति भवती एव वदतु। श्वः आरभ्य नवरात्रिपर्व आरम्भं भवति। दसरा इति अपि उच्यते। एवं वा? अस्तु, वयं किमर्थं नवरात्रिम् आचरामः? नवरात्रिः अधर्मस्य विनाशः धर्मस्य विजयः इत्यस्य प्रतीकः। ओ अस्तु, परन्तु कथम् आचर्यन्ते? अस्माकं देशे भिन्नभिन्नप्रदेशे भिन्नभिन्नरीत्या जनाः आचरन्ति। पूर्वेषु प्रदेशेषु दुर्गापूजा क्रियते। उत्तरेषु प्रदेशेषु रावणदहनं कुर्वन्ति। रावणदहनं वा? किमर्थम्? अस्मिन् अवसरे एव रामः रावणस्य हननं कृतवान्। अतः जनाः रावणदहनं कृत्वा विजयोत्सवम् आचरन्ति। अन्यत्र कथम् आचरन्ति? वदतु अम्बा। दक्षिणभारते किञ्चित् भिन्नरीत्या आचरन्ति। दक्षिणेषु प्रदेशेषु देवस्य भिन्नभिन्नपौराणिकसन्दर्भाणां पुत्तलिकाः स्थापयन्ति। तमिळुनाडुप्रदेशीयाः गोलुस्थापनम् इति अपि वदन्ति। द्रष्टुं सुन्दरं भवति किल अम्बा? आम्, बहु मनोहरं भवति। कर्नाटकराज्ये मैसूरुनगरम् इति अस्ति। तत्र विशालः प्रासादः अस्ति। तत्र महाराजस्य वंशजः परिवारः च इदानीमपि वसन्ति। तत्र अश्वानां गजानां गणः प्रादेशिकसांस्कृतिकगणाः च शोभायात्रायाः शोभं वर्धन्ते। पुरा एका देवी महिषासुरः इति राक्षसस्य वधं कृतवती। सा देवीं चामुण्डेश्वरी इति नाम्ना सर्वे पूजयन्ति। प्रासादः, मन्दिराणि, नगरं च दीपैः अलङ्कृतं भवति। द्रष्टुं बहु रमणीयं भवति। मम मित्रः जितेशः अस्ति किल? सः अहं गर्बा करिष्यामि इति उक्तवान्। तत् किम्? गुजरात् प्रदेशे देव्याः पूजा भवति। केचनाः उपवासं व्रतं च कुर्वन्ति। तत्र ते गर्बा इति नृत्यं कृत्वा सन्तोषेण पर्व आचरन्ति। एषः उत्सवः प्रतिवर्षे कस्मिन् समये आचरामः? एषः उत्सवः आश्वयुजमासस्य प्रतिपदतः दशमीपर्यन्तम् आचरन्ति। अष्टमीदिने दुर्गापूजां कुर्वन्ति। नवमीदिने आयुधनवमी इति, दशमीदिने विजयदशमी इति आचरन्ति। अम्बा, मातामहः शमी शमयते इति किमपि श्लोकां पाठयति किल? तत् कदा? तत् आयुधनवमी दिवसे। इदानीं तस्मिन् दिने सर्वे जनाः वाहनानां यन्त्राणां च पूजां कुर्वन्ति। पुरा यदा पाण्डवाः अज्ञातवासे आसन् तदा ते तेषाम् आयुधानि शमीवृक्षे स्थापितवन्तः। यदा कौरवाः विराटराजस्य उपरि युद्धं कृतवन्तः तदा ते वृक्षतः आयुधं स्वीकृत्य युद्धं कृतवन्तः। अतः वयं शमी शमयते पापं शमीशत्रुविनाशिनी, अर्जुनस्य धनुर्धारी, रामस्य प्रियदर्शिनी इति श्लोकां वदामः। आहत्य सर्वे देशवासिनः उल्लासेन उत्सवम् आचरन्ति। बहु सम्यक् भवति किल अम्बा? आम्, सत्यम्। एवं वयमपि अस्माभिः यत् दुष्टभावना अस्ति
तत् त्यक्त्वा उत्तमभावनां सद्गुणं च वर्धयामः। अस्तु अम्वा, इदानीं भोजनं कृत्वा नूतनं वस्त्रं क्रेतुं गच्छामः। दसरा पर्वणः शुभाशयाः।